ನಮಸ್ಕಾರ ಬಂಧುಗಳೇ, ಎರಡನೇ ಶ್ರಾವಣ ಶುಕ್ರವಾರದ ಈ ದಿನ ಸಾಧ್ಯಯೋಗ ಬಂದಿದೆ. ಈ ಪಾವನ ದಿನ ನಾವು ಶ್ರೀ ಬ್ರಹ್ಮಣ್ಯ ಸುಬ್ರಹ್ಮಣ್ಯರು ಹೇಳಿದ ಶ್ರೀ ಲಕ್ಷ್ಮೀ ಗಾಯತ್ರಿ ಮಂತ್ರದ 2 ಸಾಲನ್ನು ಪಾರಾಯಣ ಮಾಡಿದ್ದೇವೆ. ಈ ಮಂತ್ರವನ್ನು ಇಂದು ಶ್ರದ್ಧಾಭಕ್ತಿಯಿಂದ ಪೂರ್ತಿ 108 ಬಾರಿ ಪಾರಾಯಣ ಅಥವಾ ಶ್ರವಣ ಮಾಡಿದರೆ 100 ಪಟ್ಟು ಅಧಿಕ ಧನಲಾಭವಾಗುತ್ತದೆ, ಉತ್ತಮ ಪದವಿ ದೊರೆಯುತ್ತದೆ, ಅಂದರೆ ಉತ್ತಮ ಸ್ಥಾನಮಾನ ಲಭಿಸುತ್ತದೆ ಎಂದು, ಭಯನಾಶವಾಗುತ್ತದೆ, ಹಣಕಾಸಿನ ತೊಂದರೆಗಳು ದೂರವಾಗುತ್ತವೆ ಮತ್ತು ವ್ಯಾಪಾರ ಮಾಡುವವರಿಗೆ ನಷ್ಟವಾಗುವುದಿಲ್ಲ. ಇಂದಿನ ಮನೆಮದ್ದು ಹೀಗಿದೆ. ನಿಮಗೆ ಹೊಟ್ಟೆ ಉಬ್ಬರದ ಸಮಸ್ಯೆ ಇದ್ದರೆ, ಅಂದರೆ ಗ್ಯಾಸ್ಟ್ರಿಕ್ ಸಮಸ್ಯೆ ಇದ್ದರೆ, ವೀಳ್ಯದೆಲೆಯ ಒಳಗೆ ಅರ್ಧ ಚಮಚ ಜೀರಿಗೆಯನ್ನು ಇಟ್ಟು ಅದನ್ನು ಚೆನ್ನಾಗಿ ಕಚ್ಚಿ ತಿನ್ನಿ. ಈ ವೀಳ್ಯದೆಲೆಯನ್ನು ತಿಂದ ನಂತರ ಅರ್ಧ ಲೋಟ ಬಿಸಿ ನೀರನ್ನು ಕುಡಿಯಿರಿ. ಹೀಗೆ ಮಾಡುವುದರಿಂದ ಹೊಟ್ಟೆ ಉಬ್ಬರ ಕಡಿಮೆಯಾಗುತ್ತದೆ. ಬಂಧುಗಳೇ, ನೀವು ಚಾನಲಿಗೆ ಹೊಸದಾಗಿ ಬಂದಿದ್ದರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ, ಹತ್ತಿರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ, ಆಲ್ ಅನ್ನುವ ಆಪ್ಷನ್ ಅನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ. ನೀವು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿದರೆ ನಮಗೂ ಇನ್ನೂ ಹೆಚ್ಚು ವಿಡಿಯೋ ಮಾಡಲು ಸ್ಫೂರ್ತಿ ಸಿಗುತ್ತದೆ ಮತ್ತು ನಿಮಗೂ ನಮ್ಮ ಹೊಸ ವಿಡಿಯೋ ಅಪ್ಲೋಡ್ ಆದ ತಕ್ಷಣವೇ ಸಿಗುತ್ತದೆ. ಮಂತ್ರಶ್ರವಣ ಮಾಡುವಾಗ ಓಂ ಶ್ರೀ ಲಕ್ಷ್ಮೀ ದೇವಿಯೇ ನಮಃ ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ. ಬಂಧುಗಳೇ, ಮಂತ್ರ ಪಾರಾಯಣವನ್ನು ಶುರು ಮಾಡೋಣ. ತತ್ಸದೋಂ ಶ್ರೀಮಿತಿ ಪದೈಶ್ಚತುರ್ಭಿಶ್ಚತುರಾಗಮೈಃ ಚತುರ್ಮುಖಸ್ತುತಾ ಮಹ್ಯಮಿಂದಿರೇಷ್ಟಂ ಪ್ರಯಚ್ಛತು. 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 तत्सदों श्रीमिति पदैश्चतुर्भिश्चतुरागमैः। चतुर्मुखस्तुता मह्यमिन्दिरेष्टं प्रयच्छतु। तत्सदों श्रीमिति पदैश्चतुर्भिश्चतुरागमैः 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 चतुर्मुखस्तुता मह्यमिन्दिरेष्टं प्रयच्छतु। तत्सदों श्रीमिति पदैश्चतुर्भिश्चतुरागमैः। चतुर्मुखस्तुता मह्यमिन्दिरेष्टं प्रयच्छतु। तत्सदों श्रीमिति पदैश्चतुर्भिश्चतुरागमैः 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 चतुर्मुखस्तुता मह्यमिन्दिरेष्टं प्रयच्छतु। तत्सदों श्रीमिति पदैश्चतुर्भिश्चतुरागमैः। चतुर्मुखस्तुता मह्यमिन्दिरेष्टं प्रयच्छतु। तत्सदों श्रीमिति पदैश्चतुर्भिश्चतुरागमैः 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 चतुर्मुखस्तुता मह्यमिन्दिरेष्टं प्रयच्छतु।